चिक्लैतपसमे गृहे निचदेवीं माधरं श्रियं वासय मे कुले गन्धद्वारां तुरादर्यां नित्यपुष्टाकरीषिणीम् ईश्वरीं सर्वभूतानां त्वामिव बह्वये श्रियं मनसः काममाकूजं वाजः सत्यमधीमहे पशुराघं रूपवन्नश्यां मयश्री श्रयतां यशः कार्दमेन प्रजाभूतये च विद्महे विष्णुभक्ति च धीमहि तन्नो लक्ष्मी प्रचोदयात्। शृण्वन्त्रश्रवणाम् अमृतस्य गोपान् ज्ञामश्चापशृणोमि वाचं महीं देवीं विष्णुपत्नीं मधुरिहां प्रतीचिमेनागं वेदा विष्णुरुगाय तन्नो नीला प्रचोदयात्। हरिः ॐ श्रीं यश्रुचिप्रगता भूत्वा बहुदायाच्छमन्वः श्रियः पञ्चदशसङ्ख्यां श्रीधामश्चदञ्जभेद आनन्दः कार्दमासेवां क्षिप्रैत इति विष्णुदाः अर्षयश्रेत्रयः पुत्रां स्वजं श्रीरेवधेव सृजं श्रीरेवधेवधां पद्मानने पद्मभूरुः पद्माक्षी पद्मसम्भवे त्वं भजस्व पद्माक्षीं येन सौख्यं लभाम्यहम् अश्वधायी च गोधायी धनधायी महाधने धनं मे दुषदां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यम् अश्वश्माय विघोरधं प्रजानां भवसि माधा युष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमेश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमध्यर्धनं भायोः धनं सूर्यो धनं वसुः धनमिन्द्र बृहस्पतिर्वरुणं धनमश्रुते वैरतेयीदसोमं भिवसोमं पिबतु पुत्रः सोमं धनस्य सोमिनां मह्यं ददातु सोमिनीं न क्रोधो न दमाच्छर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेस्तनति पुष्कलमध्ये इगें बयलुदेरु भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेस्तदा परहं कृते विभावरदिव अप्रस्य विद्युताः रोहं सर्वबीजानि न्यवब्रह्मचिशोजनी ॐ हार्तिनाना परमागति परं ब्रह्म परं योगं परमात्मानं मन्ये जरञ्जोऽग्रहवन्नं भायवे मरुतगणानां प्रथमः सप्तदाः मूर्धवायो अन्यवज्रग्श्रयं भूतारं वैरयन्त्वाहुरज्ञानव्यं मरुद्यः इत्यामो हि महाबाहो रघुवीरं महाबलं गजितं महतायान्त्रं रामं क्षत्रं कृताननं वत्सरं ध्यायारब्धु सूर्यानाथु नमस्ते स्तु नारायणाय नमः सर्वाय सौन्दर्याय श्यामलैवी ध्यायामि आन्दोलि गज गज तुरंग शिबिका अश्वव्यारादि गज गज तुरंगादि समस्तवचाराख्येन रंगत्वेन
పరిపూర్ణత అనుగ్రహ కటాక్ష సిద్ధ్యర్థం శ్రీ వెంకటాచలాధీశం శ్రీయాధ్యాసీతవక్షసం స్తృతచేతనమందారం శ్రీనివాసమహం భజేహం. యేషాయ మంగళం శ్రీ వైకుంఠావిరాక్షాయ స్వామి పుష్కరణీజరే రమాయ రమమానాయ వెంకటేశాయ మంగళం. సౌమిత్రినాథానశ్చాభానదారణే సమలాబ్జ పరిపూర్ణాయాస్తు శత్రుదృక్తాయ మంగళం.